श्रीवरसिद्धिविनायकाय नमः। मुखे आचमनीयं समर्पयामि। समयामि स्नानं परमूर्छां नीलजल्लंडे। ओम यत्पुरुषेण हविषा देवकृष्णात्मविग्रहः नालनासभाध्यासे नवविध्यासु तथा नवद्वारापुराधारो नवधारनिकेतनः नवनारायणस्तुत्यो नवदुर्गा निषेवितकः अष्टांगयोग फलभूरा षष्ठावृतांबूजशनः अष्टशक्ति संवृतश्री अष्टैश्वर्यक प्रदायक भवन्तु वेदावेदं पुरुषं महान्तम् आदित्यवर्णं तमसस्तुभारे सर्वाणि रूपाणि विदित्य धीरः नामानि कृत्वा विवदन्तिरास्ते ॐ कृतवत्ति सहस्रैश्च कर्पूर सकलैः सदा नीराजनं मया देवाग्रह लक्ष्मीराष्ट्रस्य मुखे दयामास गौषजामसेः श्रीवरसिद्धिविनायकाय नमः। आनन्दकर्पूर नीराजनं दर्शयामि। नीराजनानन्तरं शुद्धाचमनीयं समर्पयामि। नीరు విడిచిపెట్టండి, కలగత్తుకోండి. అందరికీ కూడా జై గణేష్ మహారాజ్ కి జై।